देवी त्वां स्तोतुमिच्छामि साध्वीनां प्रवरां परां परात् परां च परमां न हि स्तोतुं क्षमोऽधुना स्तोत्राणां लक्षणं वेदे स्वभावाख्यानतः परं न क्षमः प्रकृतिं वक्तुं गुणानां तव सुव्रते शुद्धसत्यस्वरूपा त्वं कोपहिंसा विवर्जिता न चासक्तो मुनिस्तेनाद्यव्यक्ता च त्वया यतः त्वं मया पूजिता साध्वी जननी च यदादिति दयारूपा च भगिनी क्षमा रूपा यथा प्रसू त्वया मे रक्षिता प्राणा पुत्रधारा सुरेश्वरी अहं करोमि त्वां पूज्या मम प्रीतिश्च वर्धते नित्यं यद्यपि पूज्यां त्वं भवेत्र जगदम्बिके तथापि तव पूजां वै वर्धयामि पुनः पुनः ये त्वामाषाढसङ्क्रान्त्यां पूजयिष्यन्ति भक्तितः पञ्चम्यां मनसाख्यायां मासान्ते वा दिने दिने पुत्रपौत्रादयस्तेषां वर्धन्ते च धनानि च यशस्विनः कीर्तिमन्तो विद्यावन्तो गुणान्विताः ये त्वां न पूजयिष्यन्ति निन्दन्त्यज्ञानतो जनाः लक्ष्मीहीना भविष्यन्ति तेषां नागभयं सदा त्वं स्वर्गलक्ष्मीः स्वर्गे च वैकुण्ठे कमलाकला नारायणां सो भगवान् जरत्कारुर्मुनीश्वरः तपसा तेजसा त्वां च मनसा ससृजे पिता अस्माकं रक्षणायैव तेन त्वं मनसाभिधा मनसा देवी तु सक्ता चात्मना सिद्धयोगिनी तेन त्वं मनसा देवी पूजिता वन्दिता भवे यां भक्त्या मनसा देवा पूजयन्त्यानि सम्भृशं तेन त्वां मनसा देवीं प्रवदन्ति पुराविदः सत्वरूपा च देवी त्वं सर्वनिसेवया यो हि यद्भावयेन्नित्यं सतं प्राप्नोति तत्समम् इदं स्तोत्रं पुण्यबीजं तां सम्पूज्य च यः पठेत् तस्य नागभयं नास्ति तस्य वंशोद्भवस्य च विषं भवेत् सुधातुल्यं सिद्धस्तोत्रं यदा पठेत् पञ्चलक्षजपेनैव सिद्धस्तोत्रो भवेन्नरः सर्पसायी भवेत् सोऽपि निश्चयं सर्पवाहनः इति श्रीब्रह्मवैवर्ते महापुराणे प्रकृतिखण्डे षट्चत्वारिंशोऽध्याये महेन्द्रकृतश्रीमनसादेवी स्तोत्रम् आस्तिकमुनिमन्त्रः सर्पापसर्पभद्रं ते गच्छ सर्पमहाविश जनमेजयस्य यज्ञान्ते आस्तिकवचनं स्मरा देवी त्वां स्तोतुमिच्छामि साध्वीनां प्रवरां परां परात् परां च परमां न हि स्तोतुं क्षमोऽधुना स्तोत्राणां लक्षणं वेदे स्वभावाख्यानतः परं न क्षमः प्रकृतिं वक्तुं गुणानां तव सुव्रते शुद्धसत्यस्वरूपा त्वं कोपहिंसा विवर्जिता न चासक्तो मुनिस्तेनाद्यव्यक्ता च त्वया यतः त्वं मया पूजिता साध्वी जननी च यदादिति दयारूपा च भगिनी क्षमा रूपा यथा प्रसू त्वया मे रक्षिता प्राणा पुत्रधारा सुरेश्वरी अहं करोमि त्वां पूज्या मम प्रीतिश्च वर्धते नित्यं यद्यपि पूज्यां त्वं भवेत्र जगदम्बिके तथापि तव पूजां वै वर्धयामि पुनः पुनः ये त्वामाषाढसङ्क्रान्त्यां पूजयिष्यन्ति भक्तितः पञ्चम्यां मनसाख्यायां मासान्ते वा दिने दिने पुत्रपौत्रादयस्तेषां वर्धन्ते च धनानि च यशस्विनः कीर्तिमन्तो विद्यावन्तो गुणान्विताः ये त्वां न पूजयिष्यन्ति निन्दन्त्यज्ञानतो जनाः लक्ष्मीहीना भविष्यन्ति तेषां नागभयं सदा त्वं स्वर्गलक्ष्मीः स्वर्गे च वैकुण्ठे कमलाकला नारायणां सो भगवान् जरत्कारुर्मुनीश्वरः तपसा तेजसा त्वां च मनसा ससृजे पिता अस्माकं रक्षणायैव
तेन त्वं मनसाभिधा मनसा देवी तु सक्ता चात्मना सिद्धयोगिनी तेन त्वं मनसा देवी पूजिता वन्दिता भवे यां भक्त्या मनसा देवा पूजयन्त्यानि सम्भृशं तेन त्वां मनसा देवीं प्रवदन्ति पुराविदः सत्वरूपा च देवी त्वं सर्वनिसेवया यो हि यद्भावयेन्नित्यं सतं प्राप्नोति तत्समम् इदं स्तोत्रं पुण्यबीजं तां सम्पूज्य च यः पठेत् तस्य नागभयं नास्ति तस्य वंशोद्भवस्य च विषं भवेत् सुधातुल्यं सिद्धस्तोत्रं यदा पठेत् पञ्चलक्षजपेनैव सिद्धस्तोत्रो भवेन्नरः सर्पसायी भवेत् सोऽपि निश्चयं सर्पवाहनः इति श्रीब्रह्मवैवर्ते महापुराणे प्रकृतिखण्डे षट्चत्वारिंशोऽध्याये महेन्द्रकृतश्रीमनसादेवी स्तोत्रम् आस्तिकमुनिमन्त्रः सर्पापसर्पभद्रं ते गच्छ सर्पमहाविश जनमेजयस्य यज्ञान्ते आस्तिकवचनं स्मर।